ओम मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र विंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ तावत् अपरिमाणविस्ताच्चितकम्बल्येभ्यो न तद्धितलुकिः इत्यत्र कम्बल्यान्तस्य उदाहरणम् अस्माभिः दृष्टं द्विकम्बल्या इति। एवं खलु तत्र द्विकम्बल्या इत्येतस्य अस्माभिः तत्र विग्रहः कृतः यत् तत्र द्वाभ्यां कम्बलाभ्यां क्रीता इति। तत्र तद्धितलुकि सति एतेन ङीपः प्राप्तिः भवति स्म द्विगोः इत्यनेन, परन्तु तस्य निवृत्तिः अत्र क्रियते अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितलुकि इत्यनेन। ततः तत्र उक्तं परिमाणान्तात् द्व्याढकी इत्येव न। तत्र विस्तादीन् विहाय अन्यः कश्चन परिमाणवाचकः शब्दः यदि वर्तते तदन्तात् तु ङीप् एव भवति, तस्य निषेधः न भवति। तत्र अपरिमाणान्तात् इति निषेधस्य उक्तत्वात्। तदनन्तरं तत्र तद्धितलुकि सति एव नाम ङीप् निषिध्यते, अन्यथा न इति। तत्र पञ्चाश्वी इत्यत्र विमर्शः कृतः। एवं खलु पञ्चाश्वी इत्यत्र प्रायः गतपाठे एतत् प्रत्युदाहरणं मया त्यक्तम् अभूत् इति चिन्तयामि। पञ्चाश्वी इति प्रत्युदाहरणं, तथापि तद्विषये अधुना किञ्चित् कथयामि, ततः परम् अग्रिमस्य पाठस्य आरम्भं कुर्मः। तदेव अत्र समाहारः भवति, पञ्चानाम् अश्वानां समाहारः पञ्चाश्वी इति। नाम अत्र यः प्रत्ययः विहितः भवति सः तद्धितान्तः अण् इति प्रत्ययः भवति। नैव अणः अर्थे नैव, अत्र अण् इति प्रत्ययः एव नास्ति। पञ्चानाम् अश्वानां समाहारः तावदेव इत्येव अस्ति। तर्हि तद्धितप्रत्ययः एव न आगतः, तस्य लुगपि न भवति। लुगपि न यदि भवति तर्हि ङीपः निषेधः अपि न भवति, यतोहि तद्धितलुकि सति एव ङीपः निषेधः उक्तः वर्तते। अतः अत्र अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः इति कृत्वा द्विगोः इत्यनेन ङीपेव भवति, पञ्चाश्वी इति रूपं सिद्धं भवति। तत्र व्याख्यात्रा अयं विचारः त्यक्तः अभूत् इति कृत्वा मयापि मूले अवधानं न कृतं गतपाठे इति स्मरन्नस्मि, तथापि अधुना तद्विषये उक्तम्। अस्तु, तदनन्तरम् अस्माभिः सूत्रं पठितं काण्डान्तात् क्षेत्रे इति। तस्य अर्थः दृष्टः। क्षेत्रे यः काण्डान्तः द्विगुः ततः न ङीप् तद्धितलुकि, नाम ततः ङीप् न भवति तद्धितलुकि सति। तत्र उदाहरणम् अस्माभिः साधितं द्वे काण्डे प्रमाणम् अस्याः द्विकाण्डा क्षेत्रभक्तिः इति। अतः अत्र क्षेत्रे काण्डान्तशब्दः प्रयुक्तः, अतः तत्र द्विगोः इत्यनेन ङीप्यः प्राप्तः भवति, तस्य निषेधः अत्र उच्यते इति भावः। तदनन्तरं तत्र तदेव अत्र लुक् व्यवस्था मूले एव उक्ता। प्रमाणे दोषितगणे मात्र च इत्यनेन मात्र च प्रत्ययः भवति, तस्य प्रमाणे लः द्विगोर्नित्यमिति वार्तिकाभ्यां लोपः लुक् भवति। अतः तत्र तद्धितलुकि सति प्रकृते ङी प्राप्तः भवति, परन्तु तस्य निषेधः उच्यते एतेन। द्विकाण्डी रज्जुः इत्येतदर्थं सूत्रारम्भः इति अस्माभिः व्याख्यादिषु तत्र पठितम्। ततः परं पुरुषात् प्रमाणेन्यतरस्याम् इति अग्रिमं सूत्रं पठितम्। तत्र
प्रमाणे यः पुरुषः तदन्तात् द्विगोर्ङीवा स्यात् तद्धितलुकी इति अर्थः दृष्टः। द्वौ पुरुषौ प्रमाणम् अस्याः इति द्विपुरुषी द्विपुरुषा विकल्पेन ङीप् निषेधः। एकस्मिन् पक्षे एव न ङीप् विधानं विकल्पेन भवति, नाम एकस्मिन् पक्षे ङीप् न भवति, अपरस्मिन् पक्षे भवति। अतः द्विपुरुषी परिखा अथवा द्विपुरुषा परिखा नाम तदेव तत्र उक्तमेव। दुर्गं परितः तत्संरक्षणार्थः जलाशयः परिखा नाम जलाशयविशेषः अथवा जलपूरणाय तत्र गर्तविशेषः यः कृतः भवति तस्य अगाधता तावती भवति इति सा परिखा इत्युच्यते। तस्याः परिमाणम् एतावद् वर्तते, नाम पुरुषद्वयमिता सा परिखा अगाधा वर्तते इति तत्र उक्तं। ततः तत्र अग्रे सूत्रम् अस्माभिः आरब्धम् ऊधसो नङ् इति। अस्य सूत्रस्य गतपाठे अर्थः अस्माभिः दृष्टः। ऊधोऽन्तस्य बहुव्रीहेः अनादेशः स्यात् स्त्रियाम् इति सूत्रस्य अर्थः दृष्टः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। अथ कुण्डमिव ऊधो यस्याः इति बहुव्रीहौ कुण्डोधशब्दः तत्र विशेषमाह ऊधसो नङ् इति। ततः बहुव्रीहौ सत्तक्षणोः इत्यतः बहुव्रीहौ इत्यनुवृत्तं षष्ठ्या विपरिणम्यते, ऊधसः इत्यनेन विशेष्यते तदन्तविधिः तदाह ऊधोऽन्तस्येति इति तत्र अस्माभिः सूत्रस्य अर्थः व्याख्यायाञ्च एतावान् भागः तत्र पठितः। अयम् अस्माकं क्रमे स्त्रीप्रत्ययप्रकरणस्य 20तमः पाठः गतपाठः आसीत्। अधुना तावत् अस्माकं क्रमे स्त्रीप्रत्ययप्रकरणस्य 21तमः पाठः अथवा 21 पाठः आरब्धो भवति। तत्र उच्यते ऊधोऽन्तस्य एवं सूत्रार्थः ऊधोऽन्तस्य बहुव्रीहेः अनादेशः स्यात् स्त्रियाम् इत्युक्तं खलु। व्याख्याता कथयति अग्रे समासान्तप्रकरणस्थत्वे अपि ङित्वात् अस्यादेशत्वं बोध्यम् इति। नाम समासान्तप्रकरणे इदं पठितं वर्तते। चतुर्थाध्याये पञ्चमाध्यायस्य चतुर्थे पादे समासान्ताः इति सूत्रं तत्र आरभ्यते। एवञ्च तत्र पादसमाप्तिं यावदपि समासान्ताः इति अधिकारो भवति। तत्र व्याख्याता कथयन्नस्ति समासान्तप्रकरणस्थत्वेपि नाम समासान्तप्रकरणे इदं सूत्रम् अस्ति, तथापि अयम् अनङ् इति तत्र प्रत्ययः नास्ति, नाम समासान्तप्रत्ययत्वम् अस्य नास्ति, अस्य आदेशत्वं वर्तते। ऊधस्य इति शब्दे यः अन्त्यः सकारः तस्य सकारस्य स्थाने अयम् अनङ् भवति। तत्कथं ङित्वकरणसामर्थ्यात् ज्ञायते। यतोहि प्रत्ययत्वेन एव एतेन यदि स्थातव्यं भवेत् परतः तर्हि ङिदनुबन्धस्य अपेक्षा का वा न वा? ङिदनुबन्धस्य योजनस्य अपेक्षा न खलु स्यात्। अतः प्रकृते अत्र आदेशत्वमेव नाम ङित्वात् ङिच्च इति परिभाषायाः उपस्थित्या आदेशत्वमेव अस्य बोध्यम् इति भावः। ततः इत्यनङ्गीकृते इति मूले उक्तं खलु इति अनङ्गीकृते, अर्थात्
तदेव अनङि ङकारः इति अकारः उच्चारणार्थः नाम नकारात् परतः यः अकारः वर्तते सः उच्चारणार्थकः वर्तते। प्रथमः यः अकारः वर्तते तस्य तु अपेक्षा अस्ति। एवं खलु कथयति ङिच्च इति अन्त्यस्य सकारस्य अनङः किमवशिष्यते अन् इति अवशिष्यते। अतः ऊधस् इत्यत्र यः अन्त्यः वर्तते सकारः तस्य सकारस्य स्थाने अन् इति भवति। अतः ऊध अन् इति ऊध अन् इत्यवस्थायाम् अग्रे कथयन् अस्ति पररूपं नाम अतो गुणे इत्यनेन पररूपं भवति तत्र ऊधन्। एवं खलु कुण्ड इति उपपदमपि अस्ति खलु। उपपदमिति न बहुव्रीहौ विद्यमानं पूर्वपदमस्ति खलु। यतोहि कुण्डोधस् इति शब्दात् इति शब्दस्य वस्तुतः अनङादेशः विहितः वर्तते। अतः कुण्डोधन् इति लभ्यते। कुण्डोधन् इति रूपं वयं प्राप्नुमः। सम्यक्। अतः तत्र कथयति कुण्डोधन् इति स्थिते सति इत्यर्थः नाम इत्यस्याम् अवस्थायां नाम कस्य अयमर्थः अनङीकृते इत्येतस्य अर्थः इति भावः। सम्यक्। कथयति डाप् ङीप् निषेधेष्विति इति नाम मूले कथयति डाप् ङीप् निषेधेषु प्राप्तेषु नाम डावुहाभ्याम् अन्यतरस्याम् इत्यनेन विकल्पेन डाप् प्राप्यमाणः वर्तते अत्र। एवं खलु अनौदः लोपिनोऽन्यतरस्यां तदेव कथयन्नस्ति अग्रे व्याख्याता इति वैकल्पिके ङीपि नाम एतेन विकल्पतया ङीप् प्राप्यमाणः अस्ति। तदुभयाभावे ऋण्नेभ्यो ङीपिति तेन ङीप् यः प्राप्तः भवति तस्य ङीपः अनोबहुव्रीहेः इति निषेधे च प्राप्ते इत्यर्थः। अनोबहुव्रीहेः इत्यनेन निषेधः तत्र प्राप्यते कस्य ङीपः निषेधः प्राप्यते। सम्यक्। परन्तु कुण्डोध्नी इति प्रयोगः अपेक्षितः तत्र ईकारेण अन्ते भाव्यं ङेवपि न प्राप्नोति तस्यापि अत्र बाधः अथवा सम्प्राप्तिरेव नास्ति इति कृत्वा कथं वा तर्हि तत्र कुण्डोध्नी इति रूपं साधयितुं शक्यते इति जायते जिज्ञासा। तदर्थं रूपसाधनाय विशेषेण अग्रे सूत्रारम्भः अस्ति क्रियमाणः स च तच्च सूत्रं वर्तते अग्रे एवं बहुव्रीहेरूधसो ङीष् इति सूत्रस्य पदच्छेदः द्रष्टव्यः। तत्र बहुव्रीहेः इति पञ्चमी विभक्तिः भवति एकवचनं भवति। द्वितीयं पदं भवति ऊधसः इत्यपि पञ्चम्यन्तं भवति पञ्चमी विभक्तेः एकवचनं। ङीष् ङीष् इति तु प्रथमान्तं भवति विधीयमानं प्रातिपदिकात् प्रत्ययः परश्च इत्येतेषाम् अत्र अनुवर्तनं भवति। व्याख्याता कथयति ऊधस इति बहुव्रीहेः विशेषणम् इति तदन्तविधिः स्त्रियाम् इति अधिकृतं तदाह ऊधोन्तादिति मूले सूत्रार्थः द्रष्टव्यः। ऊधोन्तात् बहुव्रीहेः ङीष् स्यात् स्त्रियाम् इति तादृशः बहुव्रीहिः यस्य अन्ते ऊधस् इति शब्दः भवति तस्मात् स्त्रीत्वविवक्षायां ङीष् इति प्रत्ययो भवति। तदेव कुण्डोध्नी इति मूले रूपं प्रदत्तं खलु। कुण्डोध्नी कथयति अनङीकृते ङीषि अल्लोपो नः इति भावः। ऊधसोऽनङ् इत्यनेन अनङ् भवति ततः ङीष् भवति येन बहुव्रीहेरूधसो ङीष् इत्यनेन ततः अल्लोपो नः इति सूत्रम् अस्माभिः शब्दाधिकारे यत् पठितं तेन सूत्रेण तत्र ऊधस् इत्यत्र यः धकारोत्तरवर्ती अकारः वर्तते तस्य लोपः भवति। कुण्डोध्न ई कुण्डोध्नी इति रूपम् इति शब्दः भवति ततः सुप्रत्ययः भवति। हल्ङ्यायनन्तस्य लोपे सति कुण्डोध्नी इति रूपं सिद्धं भवति। कथयति ऊधस्तु क्लीबम् आपीनम् इत्यमरः। तदेव तस्य अर्थस्य शब्दस्य अर्थविषये किञ्चित् पूर्वमपि चर्चा कृता।
कोशस्य प्रामाण्यमपि अत्र प्रदत्तम्। आपीनं समन्तात् पीनं नाम स्थूलरूपं स्थूलभूतं तद् ऊधस् इत्युच्यते। अग्रे उक्तं ङीष् विधेस्तु स्वरे विशेषः फलम् इति, नाम कुतः ङीपा एव सिद्धिः न अथवा ङीप् विधानमेव कुतः न। ङीष् इति विहिते सति षिदाश्रितस्वरः तत्र प्रवर्तते, स च स्वरः स्वरप्रकरणे पठिष्यते। अग्रे स्त्रियां किमिति मूले पृच्छते खलु। स्त्रियाम् इति नाम तस्य अनुवृत्त्या अधिकारेण वा अत्र ग्रहणं कृत्वा सूत्रार्थे उक्तं खलु स्यात् स्त्रियाम् इति। नाम ङीष् विधौ स्त्रियाम् इति अनुवृत्तिः किमर्था इति प्रश्नः। कुण्डोधोधैनुकम् इति मूले उक्तं खलु कुण्डोधोधैनुकं तर्हि कुण्डम् इव ऊधः यस्य इति विग्रहः। नपुंसकत्वस्फोरणाय धैनुकमिति विशेष्यं धेनूनां समूहः इति इत्यर्थः। कस्य? धैनुकम् इत्यस्य। कथं कथयति? अचित्तहस्तिधेनोष्ठक् इसुसुक्तान्तात् कः आदिवृद्धिः क्लीबत्वं लोकात्। नाम तत्र ठक् प्रत्ययः भवति अचित्तहस्तिधेनोष्ठक् इत्यनेन समूहार्थे, तस्य समूहार्थे। अतः धेनु ठ ठकः ठ इति अवशिष्यते। इसुसुक्तान्तात् कः इति इत्यनेन सूत्रेण ठ स्थाने क इति आदेशः भवति। अतः धेनु क आदिवृद्धिः इति कथयति। नाम तद्धितेषु जामादेः इत्यनेन एकारस्य नाम धेनु इत्यत्र धकारोत्तरवर्तीयः एकारः वर्तते, तस्य एकारस्य स्थाने ऐ इति जायते। अतः धैनुक इति लभ्यते। क्लीबत्वं लोकात्, लोकात् क्लीबत्वम् अत्र भवति नपुंसकलिङ्गत्वं। तदेव कथयति। अत्र स्त्रीत्वाभावान् न ङीष् इत्यर्थः। एवं खलु, स्त्रीलिङ्गं नास्ति, अतः ङीष् अपि न भवति। कथयति ननु मास्तु ङीष् अनं तु कुतो न स्यात्। एवं खलु, नाम अस्तु ङीष् वार्यते, परन्तु ऊधसोऽनङ् इत्यनेन सूत्रेण अनं भवितुमर्हति खलु। कथयति समासान्तप्रकरणे ऊधसोऽनङ् विधौ स्त्रियाम् इत्यभावात्। तत्र तु स्त्रियाम् इति न भवति खलु, वा न वा? समासान्तप्रत्यये तर्हि तत्र वस्तुतः तत्र सूत्रार्थः कृतः कः? ऊधसः अन्तस्य बहुव्रीहेः अनगादेशः स्यात् स्त्रियाम् इति, वा न वा? तत्र स्त्रियाम् इति अर्थः कुतः कृतः? तस्यापि अत्र रहस्यस्य विमोचनं भविष्यति। यतोहि ऊधसो नङ् इत्यत्र स्त्रियाम् इत्यस्य अनुवृत्तिः न भवति खलु। कथयति तद्विधौ इति मूले उक्तं खलु। यः अनङपि न भवति अत्र कुतः? तद्विधौ स्त्रियाम् इत्युपसङ्ख्यानात् इति। तत्र स्त्रियाम् इत्यस्य उपसङ्ख्यानं क्रियते, नाम वचनं क्रियते। प्रायः वार्तिककृता क्रियते वा इति भाति, अथवा भाष्यादिषु क्रियते वा इति भाति। यतोहि वार्तिकम् इति किमपि स्यात् इति तर्हि पठेत्, परन्तु तन्न पठितवान्, मूलेपि न पठितवान्। अतः तत्र उद्ग्रन्थः द्रष्टव्यः। एवं खलु। तत्त्वबोधनिकारः अपि कथयति उपसङ्ख्यानात् लब्धम् एतत्। नाम उपसङ्ख्यानं तु एतादृशम् उपसङ्ख्यानपरं वचनं तु वार्तिककृतैः उच्यते खलु। अतः महाभाष्ये एतादृशम् उपसङ्ख्यानं कृतं स्यात्, यच्च अत्रापि स्वीक्रियते। ऊधसोऽनङ् इति समासान्तविधावपि स्वीक्रियते इति भावः। अग्रे कथयति बहुव्रीहेः किम्?
आमां वार्तिकमेव अस्ति खलु मूले स्त्रियाम् इति तद्विधौ स्त्रियाम् इत्युपसङ्ख्यानात् मया अधुना अवधानेन दृष्टं पश्यन्तु स्त्रियां तदनन्तरं वार्तिकसङ्ख्या प्रदत्ता वर्तते 3 3 6 7 इति वार्तिककृता उपसङ्ख्यानं कृतं वर्तते वार्तिकेन उपसङ्ख्यानं क्रियते इति भावः अतः अतः ऊदसोनङ् इत्यत्र स्त्रियाम् इति उच्यते इति भावः यद्यपि तत्रैव इदम् उपसङ्ख्यानं वक्तव्यं परन्तु सर्वं बोधयित्वा इदानीं प्रत्युदाहरणमपि उपस्थाप्य इदानीम् अन्ते कथयन् अस्ति अस्तु मूले व्याख्याता किं कथयति बहुव्रीहेः किम् ऊधः प्राप्ता इति विग्रहे प्राप्तापन्ने च द्वितीया इति समासे प्राप्तोधाः इति अत्र बहुव्रीहिः नास्ति ऊधः प्राप्ता ऊधः इति द्वितीयान्तं वर्तते अतः प्राप्तापन्ने च द्वितीयया इति समासविधः एकं सूत्रम् अस्माभिः अग्रे पठिष्यते अग्रे नाम तत्र समासप्रकरणे तत्पुरुषप्रपञ्चनवेलायाम् अतः प्राप्तोधाः इति भवति ततः एतत् सूत्रगतः एतावानेव विशेषः भवति इदानीं वयम् अग्रिमं सूत्रं पश्यामः अग्रे सूत्रं वर्तते सङ्ख्याव्ययादेर्ङीप् इति तत्र सङ्ख्याव्ययादेः इति एकं पदं वर्तते पञ्चम्यन्तं ङीप् ङीप् इति प्रथमान्तं भवति तत्र सङ्ख्या च अव्ययं च सङ्ख्याव्यये इति इतरेतरयोगद्वन्द्वसमासः ते ते के ते सङ्ख्याव्यये आदिनि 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 यस्य सः सङ्ख्याव्ययादिः तस्मात् सङ्ख्याव्ययादेः एवं विग्रहः अत्र कर्तव्यः इतरेतरयोगद्वन्द्वगर्भबहुव्रीहिः अत्र अस्ति ङीप् इति तु प्रथमान्तम् अस्ति एव तद् अनुपसर्जनात् प्रातिपदिकात् प्रत्ययः परश्च स्त्रियाम् इति सर्वम् अनुवर्तते व्याख्याता कथयति सङ्ख्याव्ययादेः ऊधोन्तात् स्त्रियां ङीप् स्यात् इति तादृशः शब्दः तादृशः ऊधस्य शब्दान्तशब्दः यस्य आदिः शब्दः अथवा पूर्वपदत्वेन सङ्ख्यावाचकः शब्दः कश्चन स्यात् अथवा अव्ययवाचकः कश्चन शब्दः स्यात् तत्र ङीष् न भवति तत्र ङीप् एव भवति इति भावः कथयति ङीषोपवाद इति मूले उक्तं ङीषः अपवादः अयं कथयति बहुव्रीहेरूधसो ङीष् इत्यस्य अपवादः इत्यर्थः स्वरे विशेषः तदेव ङीष् चेत् शिदाश्रितस्वरः प्राप्नोति ङीप् चेत् पिदाश्रितः स्वरः प्राप्नोति स च स्वरविशेषः अनुपदमेव पठिष्यते अग्रे स्वरप्रकरणे अस्तु कथयति सङ्ख्यादेरुदाहरति इति द्यूध्नीति कथं विग्रहः द्वे ऊधसी यस्याः इति विग्रहः इति कथयति एवं खलु कथयति अनङि नाम द्वि ऊधस् यण भवति द्यूधस् एवं किल ततः तत्र अनङ् भवति स स्थाने अन् इति आगच्छति द्यूध अन् पररूपं भवति खलु द्यूधन् द्यूधन् तद् अनङीपि द्यूधन् इ अलोपः अल्लोपः अर्थात् अल्लोपो नः इत्यनेन अल्लोपः द्यूध्न इ द्यूध्नी सुप्रत्ययः हल्याजनसोर्लोपः द्यूध्नी इति रूपं सिद्धं भवति सम्यक् अग्रे कथयति
अव्ययादेरुदाहरति अत्यूध्नीति कथयति अतिशयितम् ऊधः यस्याः इति विग्रहः। एवं रीत्या विग्रहः क्रियते। अतः इति लौकिकविग्रहः। अलौकिकविग्रहः अति ऊधस् सु समासः प्रातिपदिकसंज्ञा सुब्लुक् अत्यूधस् तदेव एतेन ङीप् अपि च बहु तत्र ऊधसोनङ्गितेन अनङादेशः अत्यूधन् इ अल्लोपः अत्यूध्नि सम्यक्। बहुरीहेरित्येव अग्रे कथयति बहुरीहेः इत्येव कथयति बहुरीहेः इत्यनुवर्तते एव इत्यर्थः। बहुरीहौ एव एषा व्यवस्था भवति इति। ऊधोतिक्रान्ता अत्यूधाः व्याख्याता कथयति ऊधोतिक्रान्तेति अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति समासस्य बहुव्रीहित्वान्नङीप् अबहुव्रीहित्वान्नङीप् नाम अत्र बहुव्रीहिः नास्ति, अत्र तु तत्पुरुषः अस्ति, अतः ङीप् न भवति। अतः अत्यूधस् सुप्रत्ययः तदेव तत्र विभक्तिकार्ये कृते सति उपधः दीर्घः भवति अत्वसन्तस्य च धातोः इति खलु असन्तत्वम् अस्ति खलु। अतः अत्यूधास् सु हलयानसोर्लोपः सस्य रुत्वविसर्गः सति अत्यूधाः अत्यूधसौ अत्यूधसः इत्येवं रीत्या रूपाणि अत्र भवन्ति। सम्यक्। व्याख्याता कथयति अत्यादयः क्रान्ताद्यर्थे इति समासस्य अबहुव्रीहित्वान् एवम् अतएव नानङ् अतः अनङपि न भवति नापि ङीष् अपि न भवति यतोहि बहुव्रीहिः नास्ति। अनङ् अपि बहुव्रीहिविषयः एव ङीप् ङीष् वा इति सर्वमपि बहुव्रीहित्वम् अपेक्षते। अत्र तु बहुव्रीहिरेव नास्ति। समीचीनं। ततः अग्रे वर्तते सूत्रम् अग्रिमं सूत्रम् अधुना अत्र पठामः वयं। तच्च एवं दामहायनान्ताच्च इति। तत्र दामहायनान्तात् इति एकं प्रथमं पदम् अस्ति सूत्रस्य पञ्चम्यन्तं पञ्चमी विभक्तिः एकवचनं च अत्र भवति। च इति अव्ययपदं भवति। दामा च हायनश्च दामहायनौ तौ अन्ते यस्य सः दामहायनान्तः तस्मात् दामहायनान्तात् इतरेतरयोगद्वन्द्वगर्भबहुव्रीहि समासः अत्र वर्तते। समीचीनं। तर्हि तत्र व्याख्याता सङ्ख्यादेः ङीप् इति च अनुवर्तते एवं खलु। तदेव अनुपसर्जनात् प्रातिपदिकात् प्रत्ययः परश्च स्त्रियाम् एते तु अनुवर्तन्ते एव। बहुव्रीहेरूधसो ङीष् इत्यतः बहुव्रीहेः इति च अनुवर्तते। सङ्ख्याव्ययादेर्ङीप् इत्यतः सङ्ख्यादेः इति च अनुवर्तते। तदा सङ्ख्यादेः नाम सूत्रार्थः द्रष्टव्यः मूले। सङ्ख्यादेः बहुव्रीहेः दामान्तात् हायनान्तात् च ङीप् स्यात् खलु। नाम सङ्ख्यादिः अपेक्षितः बहुव्रीहिः समासः। बहुव्रीहि समासे निष्पन्नं पदम् अथवा निष्पन्नः शब्दः सङ्ख्यादिः अपेक्षितः। स च दामान्तः अपेक्षितः अथवा हायनान्तः वा भवेत्। सम्यक्। कथयति व्याख्याता अव्ययग्रहणं तु नानुवर्तते, तस्य अनुवर्तनं न भवति। कुतः अस्वरितत्वादिति भावः, तत्र स्वरितत्वं न विहितं।
स्वरितेनाधिकारः इति तत्र तस्मिन् अंशे न प्रवर्तते। अतः कथयति बहुव्रीहिविशेषणत्वादेव सिद्धे अन्तग्रहणं स्पष्टार्थम्। बहुव्रीहिः चेत् एते शब्दाः अन्ते लभ्यन्ते एव खलु समासकारणात्। अतः अन्तग्रहणं स्पष्टार्थमुक्तं वर्तते। दामान्ते इति मूले किमुक्तं पश्यन्तु। दामान्ते डाप् प्रतिषेधयोः प्राप्तयोः हायनान्ते टापि प्राप्ते वचनम् इति। द्विदामन् शब्दे दामान्ते डाबुभाभ्यां व्याख्याता कथयन्नस्ति। द्विदामन् शब्दे दामान्ते डाबुभाभ्याम् अन्यतरस्यामिति डापि अनौपधारोपिणो अन्यतरस्यामिति ङीपि अनो बहुव्रीहेः इति ङी प्रतिषेधे च प्राप्ते एवं खलु। डाप् मूले उक्तं खलु डाप् प्रतिषेधयोः प्राप्तयोः नाम डाप् अपि च प्रतिषेध इत्यनयोः प्राप्तयोः नाम उभयोः प्राप्तिः भवति एवं खलु। डाप् प्रतिषेधयोः प्राप्तयोः नाम डाप् अपि च ङीपः प्रतिषेधे प्राप्ते सति अपि च हायनान्ते कथयति द्विहायनी इत्यत्र हायनान्ते अदन्तत्वाटापि प्राप्ते दामहायनान्ताच्चेति वचनमित्यर्थः। नाम एतस्य सूत्रस्य उपयोगित्वं मूले स्वयं ग्रन्थकारेण उक्तम् एवम् उपयोगित्वम् उक्तम् इत्यर्थः। उदाह्रियते द्विदाम्नीति मूले कथयति द्वे दामनि यस्याः इति विग्रहः एवं विग्रहः क्रियते। दाम नाम रज्जुविशेषः। अतः द्वे दामनि यस्याः इति विग्रहे कथयति ङीपि अल्लोप इति भावः अल्लोपो नः इति भावः। तर्हि द्विदामन् इ मकारोत्तरप्रत्ययः अकारः तस्य लोपः भवति। द्विदाम्न इ द्विदाम्नि सुप्रत्ययः तस्य हर्यादिना लोपे सति द्विदाम्नि इति रूपं सिद्धं भवति। नदीशब्दवद्रूपाणि भवन्ति। सम्यक्। अग्रे कथयति अव्ययग्रहण अननुवृत्तेः उद्दामा वडवा इत्यत्र ङीप् इत्यत्र डाप् ङीप् निषेधौ पक्षे स्तः इति भावः एवं खलु। तदेव कथयति ननु अव्ययग्रहणानुवृत्तौ किं बाधकम् इत्यतः अव्ययग्रहणेति एवं खलु। कथयति उद्दाम उत्क्रान्तं दाम यस्याः इति विग्रहः डाप् ङीप् निषेधावपि अपि न अनौधालोपिनो नत्रस्यामिति ङीप् गृह्यते अनुग्रहणे अनर्थकस्यापि ग्रहणात् अन्यथा हायन अस्तु। तर्हि अवगतं खलु। नाम उद्दाम इत्यत्र उद् इति अव्ययमस्ति खलु। अतः अव्ययपूर्वकत्वादपि तत्र डापः पक्षे ङीपः च निषेधः प्रवर्तेत। तस्मात् उद्दाम्नि इति यद्रूपद्वयम् अत्र अपेक्षितं भवेत् तद् न लभ्येत। उद्दाम्नि इति तु न स्यात् उद्दामा इति भवति। अतः अत्र डापः निषेधः अत्रापि स्यात् इति भावः एवं खलु। ग्रहण अननुवृत्तेः उद्दामा बडवा नाम अश्वा डाप् निषेधावपि पक्षे स्तः एवं खलु। अपि न किं ग्राह्यं तद् व्याख्याता कथयन्नस्ति। नाम अपि न अनौधालोपिनो नत्रस्यामिति ङीप् गृह्यते इति भावः। तस्मात् उद्दामा इति रूपमेव न स्यात् वा न वा। उद्दाम्नि इत्येव स्यात्। अपेक्षितं तु उद्दामा इति तन्न स्यात् डाबन्तं न स्यात् इति डाबुहाभ्यामन्यतरस्याम्। अतः अव्ययस्य निवारणं कृतं तस्य अनुवर्तनमत्र न स्वीक्रियते इति भावः। सम्यक्। अग्रे कथयति अथ हायनान्तस्य उदाहरति द्विहायनी बाला इति। द्वौ हायनौ यस्याः इति विग्रहः इति व्याख्याता विगृह्णाति एवं खलु। अतः
तदेव द्विहायन इति जायते खलु द्विहायन एवं द्विहायन इति शब्दात् तदेव एतेन सूत्रेण ङी प्रत्ययः भवति यस्य चैतन्येन नकारोत्तरवर्तिनः अकारस्य लोपः भवति द्विहायन् इ द्विहायनि सुप्रत्ययः तस्य हन्यायनलोपे सति द्विहायनि इति रूपं सिद्धं भवति। व्याख्याता उक्तवानेव अग्रे कथयन्नस्ति अथ त्रिहायणी इत्यत्र भिन्नपदत्वात् णत्वप्राप्तौ आह एवं त्रिहायणी तत्र किं मूले किमुक्तं तत्र वयोवाचकस्य एव नैव त्रिचतुर्भ्यां हायनस्य णत्वं वाच्यं वयोवाचकस्य एव हायनस्य ङीपणत्वं चेष्यते त्रिहायणे चतुर्हायणे वयसः अन्यत्र त्रिहायन चतुर्हायनशाला परन्तु एषः व्याख्याता किं कथयति नाम त्रिहायणी इत्यत्र भिन्नपदत्वात् णत्वप्राप्तौ आह प्राप्तौ इति न वक्तव्यं णत्वा प्राप्तौ न णत्वस्य अप्राप्तौ इति वक्तव्यं णत्वं प्राप्तमेव यदि तर्हि प्राप्तेः किं प्रयोजनं नैव प्राप्तौ सत्यां पुनः णत्वस्य किं प्रयोजनमिति अतः णत्व अप्राप्तौ आह इति वक्तव्यम् इति अहं चिन्तयामि पश्यामः अग्रे अपि किमाह त्रिचतुर्भ्याम् इति वार्तिकमस्ति खलु मूले किं त्रिचतुर्भ्यां हायनस्य णत्वं वाच्यं त्रि अथवा चतुर् इति एतस्मात् शब्दात् हायनशब्दे यः नकारः वर्तते तस्य नकारस्य णत्वं वक्तव्यम् इति अर्थः सम्यक् अग्रे कथयति नन्वेवमपि द्विहायनाशाला इत्यत्रापि ङीप् स्यात् नैव अग्रिमवार्तिकस्य कृते कथयन्नस्ति एषः कथयति नन्वेवमपि द्विहायनाशाला इत्यत्रापि ङीप् स्यात् त्रिहायनाशाला इत्यत्र तु ङीपणत्वं च स्याताम् इत्यतः आह वयोवाचकस्य एव मूले उक्तं खलु वार्तिकं वयोवाचकस्यैव हायनस्य ङीपणत्वं चेष्यते नाम वयोवाचकः यः हायनशब्दः वर्तते तत्रैव ङीप् अपि च णत्वं भविष्यति अतः त्रिहायणी चतुर्हायणी इत्यत्र ङीप् अपि भवति णत्वमपि भवति इत्यर्थः इष्यते इति व्याख्याता कथयति भाष्यकृते इति शेषः नाम भाष्यकृता तथा इष्यते इति भावः सम्यक् तर्हि तत्र उक्तं खलु मूले वयसोऽन्यत्र नाम वयोऽर्थः यत्र नास्ति तत्र तु द्विहायन त्रिहायन चतुर्हायनाशाला इति अस्ति एवं खलु तत्र वयोवाचकत्वं हायनशब्दस्य नास्ति हायनशब्दः तत्र कक्षविशेषे प्रयुक्तः वर्तते अतः तत्र ङीमपि नास्ति णत्वमपि नास्ति वार्तिक भाष्यकृतः अनुरोधेन इति इति एतावान् विशेषः अस्मिन् सूत्रे भवति इदानीं वयम् अग्रिमं सूत्रं पठामः अग्रे सूत्रं वर्तते नित्यं संज्ञाच्छन्दसोः इति सूत्रमिदं व्याख्यात्रा न व्याख्यातं दृश्यते अस्तु वयं वदामः साधयामः नित्यम् इति पदं प्रथमं पदं क्रियाविशेषणत्वेन भवति क्रियाविशेषणं भवति प्रथमान्तं केचन द्वितीयान्ततामपि स्वीकुर्वन्ति क्रियाविशेषणानां संज्ञाच्छन्दसोः इति सप्तमी विभक्तेः द्विवचनं भवति संज्ञा च छन्दश्च संज्ञा छन्दसि तयोः संज्ञा छन्दसोः
अनुपसर्जनात् ज्ञाप्रातिपदिकात् प्रत्ययः परश्च स्त्रियाम् एते अधिकाराः अत्र लभ्यन्ते। संख्याव्ययादेर्ङीपित्यतः ङीपित्यनुवर्तते। बहुव्रीहेः रूदसो ङीषित्यतः बहुव्रीहेः इत्यनुवर्तते। अनौधः लोपिनोऽन्यतरस्याम् इति सूत्रात् अनः औधः लोपिनः इति च अनुवर्तते। अतः सूत्रार्थः तत्र मूले द्रष्टव्यः। किं कथ्यते? अन्नन्ताद् बहुव्रीहेः औधः लोपिनः ङीप् स्यात् संज्ञात् छन्दसोः इति इत्युच्यते। संज्ञात्वम् अपि च वेदविषये च इति उच्यते। छन्दः नाम वेदविषयः। एवं खलु? सुराज्ञी नाम नगरी इति तदेव शोभना राजा यस्याः सा सुराज्ञी नगरी। सुराजन् इति शब्दात् ङी भवति। ततश्च तत्र लोपो न इत्यनेन अकारस्य लोपो भवति। सुराज्ञ चुत्वे सति ज्ञ इति जायते। सुराज्ञ इ एवं खलु? सुराज्ञ इ सुराज्ञी इति रूपं तदेव सुप्रत्ययः भवति। ततः सुराज्ञी इति रूपं सिद्धं भवति। कथयति? अन्यत्र पूर्वेण विकल्पः प्राप्तः इति। एवं खलु? तत्र अनौधः लोपिनोऽन्यतरस्याम् इत्यनेन विकल्पेन क्रियते। एतेन संज्ञा छन्दसोः नित्यं क्रियते इति भावः। अग्रे कथ्यते अन्यत्र पूर्वेण विकल्पः एव। पूर्वेण केन? तद् अनौधः लोपिनोऽन्यतरस्यां नाम संज्ञाविषयः यत्र नास्ति, छन्दोविषयश्च यत्र नास्ति तत्र तु अनौधः लोपिनोऽन्यतरस्याम् अष्टाध्याय्याः क्रमे यदि वयं पश्यामः इतः प्राक्तनं सूत्रं तर्हि तेन पूर्वेण विकल्पः एव। अतः वेदे तु नाम एवं नाम यथा सुराज्ञी नाम नगरी नाम तत्र संज्ञात्वमपि नास्ति, छन्दस्त्वमपि नास्ति। तथा चेत् तर्हि तु तत्र विकल्पेन एव भविष्यति इति स्मर्तव्यं। तथा चेत् तत्र तदेव पक्षे अन्नन्तत्वात् डाप् इति प्राप्यते वा तदपि द्रष्टव्यम्। एवं पूर्वं यथा अस्माभिः बहुराज्ञी बहुराजा इति निर्मितं खलु? तद् सुराज्ञी सुराजा इति डाबन्ताः अपि प्रयोगाः अत्र लप्स्यन्ते। अग्रे कथ्यते वेदे तु शतमूर्ध्नि इति। शतमूर्धानः यस्याः। अतः शतमूर्धन् इति शब्दात् अनौधः लोपिनोऽन्यतरस्याम् इत्यनेन सूत्रेण नित्यं तत्र ङी प्राप्तः भवति। परन्तु नित्यं नैव अनौधः लोपिनोऽन्यतरस्याम् इत्यनेन विकल्पेन ङी प्राप्तः भवति। परन्तु प्रकृतसूत्रेण विकल्पेन ङी भवति। अतः रूपद्वयम् अत्र लभ्यते। शतमूर्धन् इ धकारोत्तरवर्तिनः अकारस्य लोपः शतमूर्ध्न इ शतमूर्ध्नि सुप्रत्ययः हल्याजनसोर्लोपे सति शतमूर्ध्नि इति रूपं सिद्धं भवति। तदेव अत्र व्याख्यातुं महान् विशेषः न लक्षितः स्यात् व्याख्यात्रा इति कृत्वा अस्य व्याख्यानं न कृतम्। तत्त्वबोधिनीकारस्तु कथयति नित्यं संज्ञाच्छन्दसोः कथयति अनौधः लोपिनः इति विकल्पस्यापवादः आरम्भसामर्थ्यात् सिद्धेऽपि नित्यत्वे नित्यग्रहणम् उत्तरत्र विकल्प अननुवृत्तिसूचनाय कृतम् इत्याहुः। शतमूर्ध्नि इह पञ्चदाम्नीति क्वचित् पाठः स च अयुक्तः दामहायनान्ताच्च इत्येव सिद्धत्वात्। अस्तु अग्रिमं सूत्रं केवलमामक इति व्याख्याता तत्र इङ्गितं करोति। वयं पठामः। पुनः पठामि। केवलमामकभागधेयपापापरसमानार्यकृतसुमङ्गलभेषजाच्च इति
केवलमामकभागधेयपापापरसमानार्यकृतस्वङ्गरभेषजात् इति पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। तत्र केवलश्च मामकश्च भागधेयश्च पापञ्च अपरश्च समानश्च आर्यकृतश्च सुमङ्गलश्च भेषजश्च केवलमामकभागधेयपापापरसमानार्यकृतसुमङ्गलभेषजं तस्मात् केवलमामकभागधेयपापापरसमानार्यकृतसुमङ्गलभेषजात् इति समाहारद्वन्द्वात् पञ्चमी विभक्तेः एकवचनमिदं च इति अव्ययपदं भवति। व्याख्याता कथयति। किं कथयति चेत् नित्यं संज्ञाच्छन्दसोः इति पूर्वसूत्रम् अनुवर्तते। एवञ्च अनौपतः लोपिनोऽन्यतरस्याम् इति अन्यतरस्यां ग्रहणं निवृत्तम्। एवं खलु सङ्ख्याव्ययादेर्ङीप् इत्यतः ङीप् इति अनुवर्तते तदाह एभ्य इति। तदेव अन्याः अपि अनुवृत्तयः यथा यथं स्मर्तव्याः अनुपसर्जनात् प्रातिपदिकात् प्रत्ययः परश्च स्त्रियाम् इत्यादयः। किमुक्तम् एभ्यति न एभ्यः नवभ्यः नव वर्तन्ते केवलमामकादयः। एभ्यः नवभ्यः नित्यं ङीप् स्यात् संज्ञा छन्दसोः। एवं खलु संज्ञा यदि गम्यमाना भवति अथवा छन्दसः विषयो वा यदि भवति तर्हि नित्यतया ङीप् बोध्यः। कथयति व्याख्याता कथयति केवलमामकभागधेयपाप अपर समान आर्यकृत समान इति न समान आर्यकृत सुमङ्गलभेषज इत्येतेभ्यः नवभ्येत्यर्थः। अग्रे कथयति छन्दस्युदाहरति। अथोत इन्द्र केवलीर्विषः। एवं खलु अथोत इन्द्रः केवली इति। तर्हि केवली केवलशब्दात् ङीप् भवति। केवली इत्येव नित्यतया भवति। मामकीतनु केवल मामकशब्दात् ङीप् इति उदाहरति। मामकीतनु कथयति मदीयायाम् इत्यर्थः। मामक्यां तन्वाम् एवं तत्र सप्तमी भवति। सप्तम्याः लुक् भवति। एतद् ईदूतौ च सप्तम्यर्थे इत्यत्रापि अस्माभिः किञ्चित् पठितमासीत् भवन्तः स्मरेयुः। एवं खलु अग्रे किं कथ्यते अत्र युष्मदस्मदोरन्यतरस्यां किञ्चित्यणि तवकममक न कस्मात् अस्मत् शब्दात् अण् अस्मद् अण् तवकममकावेकवचने इति प्रकृतेर्ममकादेशः अस्मद् इत्यस्य स्थाने ममक इति आदेशः। सुपां सुरुपूर्वसवर्णात् छेयाडाड्याजालाः इति सप्तम्याः लुकु। एवं खलु नाम मामकी इति अस्ति खलु परन्तु सप्तम्याः लुक् तत्र भवति। कथयति अग्रे अन्यानि उदाहरणानि अपि प्रस्तुवन् अस्ति वा न वा। तदेव नित्यतया अत्र ङीपेव अपेक्षितः। प्रकारान्तरेण अन्यः प्रत्ययः प्राप्तः भवति यदि न सः भवति इति भावः। अग्रे मित्रावरुणयोर्भागधेयीस्थ तदेव संज्ञा अपि च छन्दसि इति खलु संज्ञा वा चिन्तनीया छन्दस् तत्र छन्दसः वा उदाहरणानि तत्र इमानि ज्ञेयानि। एवं खलु मित्रावरुणयोर्भागधेयीस्थः वा न वा। वेदस्य उदाहरणमिदमपि अत्र भागधेय एतस्मात् नित्यतया ङीप् भागधेयी इत्येव सर्वत्र यस्येति च इत्यनेन तत्तच्छब्दस्य अन्त्यस्य अकारस्य लोपः अपि ज्ञेयः। तदेति भागरूपनामभ्यो धेयः
नाम ध्येयप्रत्ययः अत्र वर्तते भागशब्दात् इति स्वार्थिकः ध्येयप्रत्ययः इति कथयति व्याख्यातः। स च तद्धितेषु अग्रे पठिष्यते। तर्हि भागशब्दस्य पुल्लिङ्गत्वे अपि स्वार्थिकाः प्रकृतेः क्वचित् लिङ्गवचनान्यर्ति अतिवर्तन्ते इति स्त्रीत्वम्। इदम् अग्रे पठिष्यते, तद्धितेषु एव पठिष्यते एषा व्यवस्था का। स्वार्थिकाः प्रकृतेः क्वचित् लिङ्गवचनानि अतिवर्तन्ते। नाम स्वार्थे प्रत्ययः अत्र ध्येय इति प्रत्ययः विहितः वर्तते। प्रकृतिः वर्तते भाग, अतः भागशब्दः पुल्लिङ्गे, अतः ध्येयान्तस्यापि पुल्लिङ्गत्वं स्यात् खलु स्वार्थे इति प्रत्ययः। परन्तु न तथा, क्वचित् प्रकृतेः लिङ्गवचनानि यानि भवन्ति तानि अतिक्राम्य अपि प्रवर्तन्ते इति भावना। तत् सर्वत्र न, क्वचित् प्रयोगानुसारिणी सा व्यवस्था भवति। अतः एव अत्रापि स्त्रीत्वं भवति, ङीप् च नित्यतया प्रवर्तते इति भावः। तर्हि कतीनां शब्दानाम् उदाहरणानि दृष्टानि? केवल मामक भागधेय। अग्रे पापशब्दः वर्तते, कथयति तन्वः सन्तु पापीः इति। तत्र पापीः इत्युच्यते खलु, अत्रापि ङीबन्तत्वम् अस्य नाम अत्रापि नित्यतया ङीप् इति प्रत्ययः भवति। परन्तु मूले तु पापी इति एव पाठः दृश्यते, व्याख्याता तु पापीः इति कथयति। तदेव छान्दसत्वात् तत्र सोः अलोपः ज्ञेयः। यद्यपि नदी गौरी इतिवत् हल्यादिना सोर्लोपः भवेत् खलु, अतः छान्दसत्वादेव सः वैदिकः प्रयोगः। मूले कदाचित् यः उक्तः पापी सः संज्ञा अपि भवितुमर्हति, संज्ञात्वमपि तस्य भवितुमर्हति। एवं खलु। अतः अत्रापि नित्यतया ङीबेव। कथयति पापम् अस्यास्ति, पापम् अस्य अस्ति, एवं खलु। पापम् अस्यास्ति इति अर्ष आद्यजन्तात्, नाम अर्ष आदिभ्योच् इति अग्रे पठिष्यते। पापशब्दात् अच् प्रत्ययः, यस्य चित्तनेन पकारोत्तरवर्तिनः अकारस्य लोपः, पापु अपापा इति। ततः स्त्रीत्वे नित्यतया ङीप् भवति संज्ञायां वेदे वा। पापी इति संज्ञाशब्दः, पापीः इति वेदे। तत्र नाम छान्दसत्वात् सोर्लोपा बहवः, यच्च व्याख्यात्र उदाहरणमुक्तम्। अग्रे शब्दः वर्तते अपर, तस्य मूले उदाहरणं दत्तम् अपरी। व्याख्याता कथयति उत वा परीभ्यो मघवा विजिज्ञे इति। कथयति अपरशब्दः पवर्गमध्यः इति, नाम पकारः अत्र मध्ये अस्ति, तादृशः एषः। अतः अत्रापि तदेव अपरशब्दात् नित्यतया ङीप् अपरी इति रूपं सिद्धं भवति इति भावः। समानी व आकूतीः, मूले समानी इति उक्तं खलु, अतः तदेव सङ्गच्छद्दं सम्पदद्धं सम्भोमना आंसि जानतां देवाभागे यथा पूर्वे सञ्जानाना उपासते इत्यादि मन्त्रेषु श्रूयते खलु समानी व आकूतीः। तत्रापि समानशब्दात् नित्यतया ङीप् समानी। ततः आर्यकृती इत्यस्ति खलु, मूले प्रदत्तं वर्तते आर्यकृती। कथयति आर्यकृती इति क्वचित् वेदे अन्वेषणीयं, नाम वेदे क्व प्रयुक्तम् इति द्रष्टव्यं। संज्ञात्वेन यदि व्यवह्रियते तर्हि तु आर्यकृती इति भवत्येव। सम्यक्, नित्यतया ङीप्। अग्रे कथयति अपरशब्दः पवर्गमध्य नैव एवं सुमङ्गलीरियं वधूः इति। मूले सुमङ्गली इति प्रदत्तं। सम्यक्। अत्रापि तदेव शोभनं मङ्गलं यस्याः अथवा सुमङ्गल इति शब्दः यः अस्ति, तस्मात् शब्दात् प्रकृते नित्यतया ङीप् सुमङ्गली इति संज्ञात्वेन क्वचित् व्यवहर्तुं शक्यते। तत्र नित्यतया ङीबेव। वेदे तु सुमङ्गलीः नाम सोः
अलोपः अपि दृश्यते। छान्दसत्वात् तस्य सोरलोपस्य सोः अलोपस्य साधुत्वं वक्तव्यं कथयति। इत्यत्र छन्दसि वनिपौ च इति मत्वर्थे ई प्रत्ययः। छन्दसि वनिपौ च नाम ई प्रत्ययः अपि वर्तते। तर्हि नाम ञन्तात् ई प्रत्ययः यदि, तर्हि तु सोर्लोपः न स्यात् इति चिन्तयामि। अतः ई वनिपौ इति एवं तत्र छेदः क्रियते। सम्यक्। अथवा ई प्रत्ययः आदौ सुमङ्गल इति शब्दात्, तस्मात् ङी प्रत्ययः, एवं खलु। तत्र अस्य सूत्रस्य अर्थमेकवारं पश्यामः। किञ्च तत्र उदाहृतम् इत्यपि नैव, वार्तिकमिदं प्रायः इति चिन्तयामि। अस्तु, अग्रे आगमिष्यति वैदिकप्रकरणे क्वचित्, तत्र द्रक्ष्यामः। भवतु। कथयति इति मत्वर्थे ई प्रत्ययः। आम्, नाम मङ्गलम् अस्याः वर्तते इति मङ्गली, सत्यं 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 मत्वर्थः खलु, स्पष्टमेव कथयन् अस्ति, द्रष्टव्यमिति नास्ति। तर्हि ई प्रत्ययान्तात् पुनः ङीप्, नित्यतया ङीप्। नाम पुल्लिङ्गे अपि वेदे वा संज्ञायां च गम्यमानायां ङीप् एव। ङीपः निवृत्तिः न। परन्तु वेदे ङीबन्तत्वं यदि, तर्हि छान्दसत्वात् तत्र सोर्लोपाभावः अवगन्तव्यः। संज्ञात्वं यदि, तर्हि तु सुमङ्गली इति सोर्लोपे क्लेशो नास्ति हल्ङ्यादिना। अग्रे अस्ति भेषजी, अन्तिमशब्दः खलु। कथयति शिवारुद्रस्य भेषजी इति कथयति। भेषजशब्दः रोगनिवर्तके औषधे प्रसिद्धः। अत एव सूत्रात् स्त्रीत्वमपि, नित्यतया स्त्रीत्वं भवति, ङीप् नित्यं भवति इति भावः। यद्वा भेषजः इयम् इत्यर्थे अणि, इकारस्य एकारः अदेव निपातनात् खलु। नाम भेषजः इयं तस्येदम् इत्यनेन अणप्रत्ययः, पुनः इकारस्य एकारः, ऐकारो न भवति, एकारः एव, नाम आदिवृद्धिः न भवति निपातनवशात्, एवमपि अत्र चिन्तयितुं शक्यते इति भावः। अग्रे संज्ञायामपि एवमेव सर्वत्र ङीबुदाहार्यः इति। तर्हि मूले यानि उक्तानि उदाहरणानि तानि वेदे उक्तानि, अन्यथा संज्ञायाम् अपि एवमेव रूपाणि भवन्ति, तत्र पृथक्तया वक्तव्यानि इति नास्ति इति कृत्वा कथयन् अस्ति एषः। कथयति संज्ञाछन्दोभ्याम् अन्यत्र तु केवला मामिका इत्यादि, तत्र तु टाब् भविष्यति इति भावः। कथयति ननु अण्णन्तत्वादेव टिड्ढाण इति ङीपि सिद्धे मामकग्रहणं व्यर्थं खलु, वा न वा। मामकग्रहणं व्यर्थमित्यतः मामकग्रहणं, यतोहि तत्र एतदुक्तं खलु अस्माभिः, किं पूर्वं युष्मदस्मदोरण्यतरस्याङ्खञ्च इत्यनेन अणप्रत्ययः भवति। तर्हि अण्णन्तत्वात् टिड्ढाण इत्यनेनैव ङीप् भवति खलु। तर्हि मामकग्रहणं कुतः ङीबर्थं, तदेव मामग्रहणं नियमार्थम् अण्णन्तत्वादेव सिद्धेः, नाम नियमार्थं। कः नियमः, सः उक्तः एव मूले। तेन लोके असंज्ञायां मामिका, लोके असंज्ञायां च गम्यमानायाम् अण्णन्तत्वमस्ति चेदपि मामिका इत्येव रूपं भवति इति भावः। अन्यथा मामकी इति किमपि अनिष्टं लोके न प्रयोक्तव्यम् इति विशेषः, सैद्धान्तिकः विशेषः अस्ति एषः। समीचीनम्। आम्, अग्रे किं कथयति इति चेत्, आम्, इदानीम् अग्रे अग्रिमं सूत्रं वर्तते, तत् सूत्रम् अस्माभिः पठनीयं वर्तते। अन्तर्वत्पतिवतोर्नुकु इत्यस्ति। तत्र अन्तर्वत्पतिवतोः इति एकं पदं वर्तते, षष्ठीविभक्तेः द्विवचनान्तं भवति। नुकु इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति।
अनुपसर्जनात् प्रातिपदिकात् प्रत्ययः परश्च स्त्रियाम् इत्येते अधिकाराः अत्र अनुवर्तन्ते। ततः सूत्रार्थः द्रष्टव्यः। कथयति एतयोः स्त्रियान्नुगिति अन्तर्वच्च पतिवच्च अन्तर्वत्पतिवतौ तयोः अन्तर्वत्पतिवतोः एवं रीत्या एवं खलु। एतयोः कयोः नाम अन्तर्वत् पतिवत् इति अनयोः द्वयोः अनुपसर्जनभूतयोः प्रातिपदिकयोः नुगागमः भवति स्त्रीत्वविवक्षायाम् इत्युच्यते। व्याख्याता कथयति एतयोः स्त्रियान् नुगिति, मूले उक्तमेव खलु। एतयोः स्त्रियान् नुगिति कथयति, अग्रे कथयति कित्वसामर्थ्यात् अयमागमः। कित्वं विहितं खलु, अतः अयम् आगमः, न तु प्रत्यय इति भावः। कित्वात् अन्तावयवः, अन्तर्वत् न पतिवत् न इति स्थिते आह। न इति अस्ति खलु, तत्र व्याख्यायां यः न अस्ति सः हल्त्वेन पठनीयः, तत्र स्वरः नास्ति, स्वरांशः नास्ति इत्यतः आह ऋन्नेभ्यो ङीपिति। इतः अग्रे वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे एषः 21तमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः।